लोकमहेश्वरम्। असम्मूढः सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानसम्मोहा क्षमा सत्यं तमः सुखं दुःखं भवो भावो भयं च अहिंसा समता तुष्टि तपो दानं यशो यशः भवन्ति भावभूतानाम् अत एव पृथक्। महर्षयः सप्तपूर्वे चत्वारो मनस्ततः मानसा जाता येषां लोक इमां प्रजा। एतां विभूतिं योगं च सोऽभिकम्पेन योगेन युज्यते न संशयः। अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां भूतात्मनः। मच्चित्ता मत्ततः बोधयन्त विपश्यनम् तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपय।